ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र विसर्गसन्धिप्रकरणे भवामः। अस्य विसर्गसन्धिप्रकरणस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् सप्तमे पाठे इसुसोः सामर्थ्ये इति सूत्रगतः विचारः अस्माभिः कृतः। तत्र विशेषेण किन्नाम सामर्थ्यम् इति विषये अस्माभिः तत्र चर्चा कृता। तत्र एकार्थिभावसामर्थ्यं व्यपेक्षासामर्थ्यं च इति द्विविधं सामर्थ्यं भवति। प्रकृते सूत्रे तु व्यपेक्षासामर्थ्यमेव गृह्यते इति उच्यते। ततश्च सर्पिष् करोति, सर्पिः करोति, धनुष् करोति, धनुः करोति इति वाक्येषु नाम अनयोः वाक्ययोः विद्यमानपदानां मिथः व्यपेक्षा वर्तते इति कृत्वा अत्र षत्वविकल्पः सिद्ध्यति। ततश्च तत्र प्रत्युदाहरणमपि अस्माभिः दृष्टं। यत्र सामर्थ्यं न भवति तत्र इदं कार्यं न भवति। तत्र दृष्टं तिष्ठतु सर्पिः पिबत त्वमुदकम् इति दृष्टं। तत्र तु तत्र सर्पिः अपि च उदकम् अनयोः मिथः अन्वयः न भवति इति कृत्वा तत्र षत्वम् अपि न भवति इति। अपि च इदुदुपधस्य च प्रत्ययस्य इत्यनेनापि तत्र षत्वं न भवति इति अस्माभिः तत्र दृष्टं। तदनन्तरं तत्र सूत्रमारब्धं नित्यं समासे नुत्तरपदस्थस्य इति। तेन सूत्रेण तत्र उक्तं यत् इसुसोः विसर्गस्य अनुत्तरपदस्थस्य समासे नित्यं शः स्यात् कुप्वोः परयोः इति। तेन सर्पिष्कुण्डिका इति रूपम् अस्माभिः साधितं। ततः अनुत्तरपदस्थस्य इति किम् इति प्रत्युदाहरणं दृष्टं। नाम यदा अनुत्तरपदस्थः सः इस् इति प्रत्ययः न भवति तस्मात् लब्धः यः विसर्गः तस्य षत्वं न भवति। अतः परमसर्पिः कुण्डिका इत्यत्र विसर्गस्य श्रवणं भवति, षत्वं न भवति इति तत्र उच्यते। एवं खलु? तत्र वस्तुतः परमसर्पिः कुण्डिका इत्यत्र विसर्गः एव गतपाठे मया विकल्पेन इति उक्तं प्रायः इदुपधस्य इति न, तेनापि न। कुतः? यतः प्रत्ययावयवभिन्नस्य एव तेन षत्वं क्रियते। एवं खलु? अयं तु प्रत्ययावयवभूतः, अतः तेनापि न। अतः परमसर्पिः कुण्डिका इति विसर्गः एव इति तत्र किञ्चित् परिष्कुर्वन्तु भवन्तः। अस्तु, ततः अग्रे विचारः आरब्धः यतः सर्पिष्कुण्डिका इति यः शब्दः प्रकृते दृश्यते, उदाहरणत्वेन यः स्वीकृतः, सः नित्यं समासेनुत्तरपदस्थस्य इत्यनेन एव खलु सिद्ध्यति। अतः तस्य उदाहरणस्य तत्र पठनस्य किं प्रयोजनम्? सर्पिष्कुण्डिका इति एतस्य तत्र पठनस्य किं प्रयोजनम्? तत्र षत्वार्थं खलु पठ्यते, तर्हि तत्र किमर्थं पठितम्? अनेनैव सिद्ध्यति इति चेत् तत्र मूले अस्माभिः या पङ्क्तिः उक्ता समाधानरूपेण तस्याः पङ्क्तेः ईषदिव तत्र अर्थः सामान्येन दृष्टः। किं? कस्कादिषु सर्पिष्कुण्डिका शब्दः असमासे व्यपेक्षा विरहेऽपि षत्वार्थः। नाम असमासे यत्र व्यपेक्षा नास्ति, व्यपेक्षायाः अभावे सत्यपि षत्वं भवतु तदर्थं। व्यपेक्षायां नित्यार्थश्च, व्यपेक्षायां सत्यां तु नित्यतया षत्वं भवतु इति ज्ञापनाय तत्र सर्पिष्कुण्डिका इति पाठः पठितः इति शब्दस्य पाठः कृतः। तत्र कथयति परमसर्पिः कुण्डिकेति नैव
आदौ तत् पश्यामः। गतपाठस्य अन्ते व्याख्यायाः का पङ्क्तिः पठिता इति चेत् तत्र पूर्वपक्षोपस्थापनपरा पङ्क्तिः आसीत्। सा इत्थम्: इदुदुबधस्य इति षत्वं स्यात् अत्र विसर्गस्य प्रत्ययैकदेशतया प्रत्ययभिन्नत्वात् इति। नैव, ततः परम् अग्रिमा पङ्क्तिः इत्थमासीत्: ननु अनेनैव सिद्धे कस्कादिषु सर्पिष्कुण्डिका शब्दपाठः व्यर्थः इत्यत आह कस्कादिष्विति। एतावान् भागः व्याख्यायामपि स्पृष्टः। इतः अग्रे अधुना पठनीयं वर्तते। एवञ्च तत्र अयं सप्तमः पाठः अस्य विसर्गसन्धिप्रकरणस्य आसीत्। अधुना अष्टमः पाठः तत्र अस्य विसर्गसन्धिप्रकरणस्य भवति आरब्धः। तत्र कथयति व्याख्याता व्यपेक्षा विरहेऽपि इति, नाम मूले यत् समाधानं दत्तं तस्य व्याख्यानं कुर्वन् कथयति। एवं खलु? तर्हि व्यपेक्षा विरहस्थानं दर्शयति। किं? तिष्ठतु सर्पिः कुण्डिकां पश्य इत्यादौ। प्रकृते व्यपेक्षा नास्ति। कुतः? सर्पिषः अन्वयः तिष्ठतु इत्यत्र वर्तते। कुण्डिकाम् इत्यस्य अन्वयः पश्य इति क्रियायां वर्तते। अतः प्रकृते सर्पिः कुण्डिका अनयोः तत्र परस्परं सम्बन्धः नास्ति, अन्वयः नास्ति। सम्बन्धः भावात् अत्र व्यपेक्षा अपि नास्ति। नाम व्यपेक्षारूपं सामर्थ्यमत्र नास्ति, अत्र नास्ति। परन्तु एतादृशव्यपेक्षा विरहे स्थले अपि षत्वं दृश्यते। एवं खलु? तिष्ठतु सर्पिष्कुण्डिकां पश्य, एवम् अपि वाक्यं दृश्यते। अतः किञ्च अत्र समासोऽपि नास्ति। अतः समासाभावे व्यपेक्षा विरहे च, अर्थात् व्यपेक्षाभावे च, व्यपेक्षायाः विरहः अर्थात् अभावः अपि तत्र षत्वं भवतु। एतदर्थं सर्पिष्कुण्डिका इति शब्दः तत्र पठितः कस्कादिगणे। यद्यपि सत्यं नित्यं समासेन उत्तरपदस्थस्य इत्यनेन सिद्ध्यति, परन्तु समासे सिद्ध्यति सर्पिष्कुण्डिका। असमासे अपि षत्वम् अपेक्षितं, अव्यपेक्षायां सत्याम् अपि षत्वम् अपेक्षितम्। एतदर्थं तत्र अस्य पाठः क्रियते इति समाधानम्। अपि च व्यपेक्षायां नित्यार्थश्च, व्यपेक्षा यत्र भवति तत्र नित्यं षत्वं भवति, तदर्थम् इति विषयद्वयस्य ज्ञापनाय सर्पिष्कुण्डिका शब्दः कस्कादिगणे पठितः इत्यर्थः। अग्रे कथयति: सामर्थ्याभावाच्च इसुसोः सामर्थ्ये इति च न भवति इति। एकक्षणं ततः पूर्वम् एका पङ्क्तिः मया त्यक्ता, तत्र पश्यन्तु। अत्र च असमासत्वात् नित्यं समासे इति न भवति। क्व? अस्मिन् वाक्ये। कस्मिन् वाक्ये? तिष्ठतु सर्पिः कुण्डिकां पश्य इत्यत्र नित्यं समासे अनुत्तरपदस्थस्य इति न भवति। कुतः? समासः एव नास्ति। अग्रे कथयति: सामर्थ्याभावाच्च इसुसोः सामर्थ्ये इति च न भवति। सामर्थ्यं नास्ति। कुतः? यतः सर्पिः कुण्डिका इत्यनयोः द्वयोः अपि पृथक् पृथक् स्थलेषु अन्वयः वर्तते, सम्बन्धः वर्तते। अतः एवं खलु? अतः इसुसोः सामर्थ्ये इत्यपि तत्र न भवति। परन्तु आभ्यां यत् कार्यं क्रियते तत् तत्र अपेक्षितं। किं? षत्वं क्रियते किल? नित्यं समासे इत्यनेनापि षत्वं क्रियते, इसुसोः सामर्थ्ये इत्यनेनापि षत्वमेव क्रियते। परन्तु तयोः अपेक्षाः सन्ति। समासे अथवा व्यपेक्षायामेव क्रियते उभाभ्यां षत्वं। न,
इसुसो सामर्थ्य इत्यस्य कृते तु समासः नापि अपेक्षितः, परन्तु समासे अर्थात् एतेन समासे क्रियते। केन? नित्यं समासे इति। इसुसो सामर्थ्य इत्यनेन व्यपेक्षायां सत्यामेव क्रियते। प्रकृते सर्पिष्कुण्डिका इत्यत्र समासः नास्ति चेदपि, व्यपेक्षा नास्ति चेदपि षत्वं भवतु। तदर्थं सर्पिष्कुण्डिका इत्यस्य शब्दस्य पाठः कस्कादिगणे कृत इति अर्थः। सम्यक्। अग्रे उच्यते प्रत्ययावयवत्वात् इदुदुपधस्य इत्यपि न। प्रत्ययावयवत्वं वर्तते खलु, अतः इदुदुपधस्य च प्रत्ययः इत्यपि अत्र न प्रवर्तते। अतः सर्पिष्कुण्डिका इत्यत्र असमासे व्यपेक्षायाः अभावे चापि षत्वं भवतु, तदर्थं तत्र अस्य पाठः कर्तव्यः। तदेव अग्रे कथयन्नस्ति। अतस्तत्र षत्वप्राप्त्यर्थं कस्कादिषु पाठ इति भावः। अतः विचिन्त्य सूत्रकारेण तत्र अयं शब्दः पठितः वर्तते। व्यर्थः नास्ति तत्र पाठः। अनेन सूत्रेणापि नित्यं समासे इत्यादिना अपि अस्य विधानं वैयर्थ्यं न भजते इति। एवं खलु। तत्र वृत्तीकृता अन्यानि अपि उदाहरणानि अत्र सन्ति वा उक्तानि इति एकवारम् अहं द्रष्टुकामः। स्थीयतां वदामि। सोपदादौ इदुपधस्य तिरसो द्विस्त्री इसुसोः नित्यं समासेनुत्तरपदस्थस्य सः कथयति कानिचन उदाहरणानि। पश्यन्तु। सर्पिष् करोति सर्पिः करोति इति तु न नित्यम् इत्यत्र पश्यामः। नित्यं समासे इत्यत्र सर्पिषः कुण्डिका सर्पिष्कुण्डिका, तदनन्तरं धनुष्कपालं सर्पिष्पानं। सम्यक्। सर्पिष्पानं धनुष्कुलं, तर्हि सर्पिष्पानम् इत्येव वक्तव्यं समासे। अस्तु। अस्माभिः विचारः सः यः कृतः सः तु सर्पिष्कुण्डिका शब्दविषयेन, तत्सः तु विचारः कस्कादिगणे तस्य पाठस्य विषये कृतः। नाम कस्कादिगणे तस्य पाठस्य किं प्रयोजनम् इत्यस्मिन् विषये कृतः, तावदेव। अग्रे किं कथयति? व्यपेक्षायाम् इति। मूले उक्तं खलु व्यपेक्षायां नित्यार्थश्च, अर्थात् इदं सर्पिष्कुण्डिकायाः इत्यत्र इत्यर्थः। नाम व्यपेक्षायां नित्यार्थश्च इति यदुक्तं तद् सर्पिष्कुण्डिकायाः इत्यस्मिन् प्रयोगे अथवा इत्यत्र एतत् प्रयोगार्थम् इदं वचनम् उक्तं मूले, व्यपेक्षायां नित्यार्थश्च इति। तत्र कथयति। तत्र इसुसोः सामर्थ्ये इति विकल्पप्राप्तौ नित्यषत्वार्थः कस्कादिषु पाठ इति भावः इति। खलु। नित्यार्थं तत्र पाठः क्रियते। सर्पिष्कुण्डिकायाः इत्यत्र एवं खलु। सर्पिष्कुण्डिकायाः इत्यत्र समासे तु अस्माभिः नित्यं समासे अनुत्तरपदस्थस्य इत्यनेन षत्वं विहितम्, एवं खलु। असमासे अपि तत्र नित्यतया षत्वं भवतु इति वा? अतः एव खलु व्यपेक्षायां नित्यार्थश्च। व्यपेक्षा मात्रं वर्तते, असमासश्च वर्तते, तत्र नित्यतया षत्वं भवतु, तदर्थम् अपि तत्र अस्य पाठः वर्तते इति। अतएव कथयति खलु इसुसोः सामर्थ्ये इति विकल्पप्राप्तौ नित्यषत्वार्थः कस्कादौ पाठः इति भावः इति उक्तं। तर्हि एवं रीत्या प्रयोजनम् अत्र भवति सर्पिष्कुण्डिका इति शब्दस्य कस्कादिगणे पाठस्य। एवं खलु इति अयं कश्चन विशेषः अत्र ज्ञातः। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं। किम्? अतः कृकमेकं सकुम्भपात्रकुशाकरणीष्वनव्ययस्य इति।
तत्र अतः इति पञ्चमी विभक्तेः एकवचनं भवति। कृकमेकंसकुम्भपात्रकुशाकर्णीषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। अनव्ययस्य इति षष्ठी विभक्तेः एकवचनान्तं भवति। समीचीनं। प्रकृते विग्रहः कर्तव्यः। आदौ द्वितीयं पदं यद्वर्तते तस्य विग्रहं पश्यामः। कृच कमिश्च कंसश्च कुम्भश्च पात्रञ्च कुशा च कर्णी च कृकमि कंसकुम्भपात्रकुशाकर्ण्यः तासु कृकमि कंसकुम्भपात्रकुशाकर्णीषु इतरेतरयोगद्वन्द्वसमासः भवति। इदानीं तृतीयस्य पदच्छेदं पश्यामः। न अव्ययम् अनव्ययं तस्य अनव्ययस्य एवं भवति। प्रकृते नित्यं समासेन उत्तरपदस्थस्य इति अनुवर्तते। विसर्जनीयस्य सः इत्यस्मात् सः विसर्जनीयस्य इति उभयमपि आयाति। ततश्च संहितायाम् इति च लभ्यते। सम्यक्। ततः तत्र किं कथयति व्याख्याता तत् पश्यामः। अत इति पञ्चमी विसर्जनीयस्य इति नित्यं समासेन उत्तरपदस्थस्य इति चानुवर्तते। तदाह अकारादित्यादिना सूत्रे पश्यन्तु, अर्थं पश्यन्तु। अकारात् उत्तरस्य अनव्ययस्य विसर्गस्य समासे नित्यं सकारादेशः स्यात् करोत्यादिषु परेषु। अनव्ययस्य एतदनन्तरं मम पुस्तके किञ्चित् असंहिता अपेक्षिता, स्पेस् अपेक्षितं तन्नास्ति, तत् सम्यक् कुर्वन्तु। येषां तु पुस्तके सम्यक् अस्ति तत्र चिन्ता नास्ति। किं पुनः पश्यन्तु। अकारात् उत्तरस्य समीचीनम्। अनव्ययस्य विसर्गस्य नाम तादृशः विसर्गः यः अकारात् परतः भवेत्। कस्यचित् अव्ययस्य अपि सः विसर्गः न स्यात्, अपि च समासे सः विसर्गः लब्धः स्यात्, तस्य नित्यं सकारादेशः भवति। कदा? करोत्यादिषु परेषु। यदा तस्मात् विसर्गात् परतः कृ कमि कंस अथवा कुम्भः अथवा पात्र अथवा कुश इत्यादयः एते ये परिगणिताः ते यदा भवन्ति। कृ कमि कंस कुम्भ पात्र कुश कर्णी एते सप्त शब्दाः खलु अत्र परिगणिताः। अतः एतेषु क्रमशः यदा एते परतः भवन्ति तदा। तर्हि एकमेकं स्वीकृत्य उदाहरामः। प्रथमम् उदाहरणम् अयस्कारः। तर्हि तत्र समासः अत्र भवति एवं किल। अयः करोति इति अयस्कारः इति वक्तव्यम् एवं किल। कर्मण्यण् इत्यनेन प्रकृते अणप्रत्ययः भवति। समासविधानं भवन्तः अग्रे पठिष्यन्ति समासप्रकरणे एवं खलु। तथापि तत्र नाम लाघवेन उच्यते। अयः करोति इति अयस्कारः। तत्र अयस् इति उपपदपूर्वकात् कृ धातोः अणप्रत्ययः भवति। कर्मण्यण् स च कृतप्रत्ययः। अयस् कृ अणः अवशिष्यते। अचोण्यणिति इत्यनेन कृ इत्यत्र विद्यमानः यः ऋवर्णः तस्य आर् इति वृद्धिः। अयस् क आर् अयस्कार। सम्यक्। इदानीम् अयस् इति यः वर्तते तत् पूर्वपदमत्र वर्तते। उत्तरपदं कार। अयस् इत्यस्य सकारस्य ससजुषोरुः इत्यनेन ऋत्वं भवति। तस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः भवति। अयः कार इत्यवस्थायां कुपोः कफौ च इत्यनेन जिह्वामूलीयत्वं विसर्गत्वं च प्राप्तं भवति। तत्प्रबाध्य प्रकृते अतः कृगमे इत्यादिना सूत्रेण नित्यतया विसर्गस्य सकारादेशः एव भवति। अतः अयस्कार सुप्रत्ययः सस्य रुत्विसर्गे सति अयस्कारः इति रूपं सिद्धं भवति।
अग्रे व्याख्याता कथयति एवम् अग्रेपि, नाम अग्रे विद्यमानानि रूपाणि अपि एवमेव ज्ञातव्यानि। किं तत्र उच्यते? अपि च सूत्रार्थग्रहणसमये इदमपि उक्तं खलु, न तु उत्तरपदस्थस्य इति, नाम अनुत्तरपदस्थस्य इत्यपि अनुवर्तते, तदपि बुद्धौ स्थापनीयं। तस्य प्रयोजनम् अग्रे वक्ष्यते, प्रत्युदाहरणेषु वक्ष्यते। परमयशःकारः इत्यत्र वक्ष्यते बहुधुना। द्वितीयम् उदाहरणं, द्वितीयः शब्दः कः अस्ति अथवा द्वितीयः धातुः कः पठितः तत्र? कमि इति। कमौ कान्तौ इति धातुः भवति। कम् तत्र इकानिर्देशः कृतः वर्तते। कृ धातौ परतः तु उदाहरणम् अयस्कारः इति दृष्टमेव। कम् धातौ परतः उदाहरणं दीयते अयस्कामः इति। तत्र अयः कामयते इत्यस्मिन् विग्रहे अयस् अम् इति उपपदपूर्वकत्वात् कम् धातोः अण् प्रत्ययः अणिसति अत उपधायाः इत्यनेन कम् धातोः यः अकारः तस्य दीर्घः क्रियते। काम अकाम। तत्र प्रातिपदिकसंज्ञया सुब्लुक् भवति, अयस् काम इति लभ्यते इति स्थितिः भवति इत्यर्थः। तत्र अयस् इत्यत्र यः सकारः तस्य सकारस्य ऋत्वं ससजुषोरुः इत्यनेन विसर्गः अयः काम इति लभ्यते। तत्रापि तदेव जिह्वामूलीयत्वं प्राप्तं भवति, परन्तु तमपि प्रबाध्य, जिह्वामूलीयमपि प्रबाध्य प्रकृते अनेन सूत्रेण नित्यं सत्वम्, अतः अयस्कामः इति रूपं सिद्ध्यति। अयो नाम लौहस्य नामान्तरं भवति अयस्। अन्येपि अर्थाः भवितुमर्हन्ति, तदर्थं कोशः द्रष्टव्यः। तृतीयशब्दः कः सूत्रे? कंस इति। तत्र किं श्रूयते? अयस्कंसः। तत्र कथं विग्रहः? षष्ठी तत्पुरुषः तत्र कार्यः। अयसः कंसः अयस्कंसः इति। नाम पात्रविशेषः कंसपदवाच्यः भवति। कृष्णस्य मातुलः तु अत्र न, यतः सः अयसः नासीत्, सः तु पञ्चभूतनिर्मितस्य रक्तमांसास्थिमयस्य पिण्डस्य कश्चन आकारविशेषः आसीत्। अस्तु, भवतु नाम अयस्कंसः। तर्हि अयसः कंसः नाम पात्रविशेषः। तर्हि अयस्कंस इत्यवस्थायाम् अत्रापि पूर्वपदम् अयस् इत्यस्य ऋत्वं विसर्गः तस्य जिह्वामूलीयत्वं प्राप्तं भवति। तत्प्रबाध्य प्रकृते तस्य सकारः अनेन सूत्रेण नित्यतयैव भवति, अतः अयस्कंसः इति सिद्ध्यति। अग्रे किमस्ति? पात्रं। सम्यक्। तर्हि अयसः पात्रम् अयस्पात्रम्, अत्रापि तद्वदेव षष्ठीसमासः अयस्पात्र इति स्थितिः भवति। तत्र सोः विसर्गः, विसर्गस्य च जिह्वामूलीये प्राप्ते अनेन तत्र नित्यसत्त्वविधानं क्रियते। अयस्पात्रम् इति सिद्ध्यति। अग्रे अस्ति कुशाशब्दः। तत्र उदाह्रियते, उदाहरणं साधनीयं वर्तते। अयस्कुशा। एवं खलु? तत्र विशेषणविग्रहं दर्शयति। नाम अत्र भवन्तः अयसः कुशा इति विग्रहं न कुर्युः, अतः सावधानं कुर्वन्नस्ति। अस्मान् मूले किं कथयति? अयस्सहिता कुशा। तत्र अयसः कुशा न भवितुमर्हति खलु। लौहस्य कुशा दृष्टा वा कदापि लोके? न खलु। सा तु तृणमयी भवति, घासस्य भवति, अथवा घासविशेषः सः। अतः अयस्सहिता कुशा इति अत्र उत्तरपदलोपः आश्रितः। मुखसहिता नासिका, मुखनासिका इत्यत्र पठितं खलु, तद्वद् अत्रापि अयस्सहिता कुशा, अयस्कुशा। शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इत्यनेन वार्तिकेन सहिता इत्यस्य लोपः क्रियते, अतः अयस्कुशा इति लभ्यते। ततः
व्याख्याता किं कथयति नाम अयस्कुशा इत्यवस्थायां तदेव सस्य ऋत्वं विसर्गः भवति, विसर्गस्य सत्वं भवति, अयस्कुशा इति सिद्ध्यति। ततः व्याख्याता किं कथयति इति चेत् अयसो विकारः इति तु नोक्तम्। क्व अयसो विकारः इति तु नोक्तं, कुतः जानपदकुण्डकोणस्थलभाजनाग इत्यादि सूत्रमग्रे पठिष्यते, तेन अन्यथा ङीष् भवति स्म। जानपदकुण्डकोणस्थलभाजनागनीलकुशकामुककबराद्वृत्तिमत्राक्षाणा इत्यादिना इति सूत्रमग्रे पठिष्यते। तस्य सूत्रस्य पठनेन विना अत्र अवगमनं न भवति। अतः तत्सूत्रं पठनीयं सम्यक्। किमुच्यते? जानपदकुण्डकोणस्थलभाजनागकालनीलकुशकामुककबराद्वृत्तिमत्रावपनाकर्तृमाषाणास्थौल्यवर्णनाच्छादनायो विकारमैथुनेच्छा केशवेशेषु इति सूत्रम्। तत्र उच्यते जानपदादिभ्यः एकादशभ्यः प्रातिपदिकेभ्यः एकादशसु वृत्त्यादिषु अर्थेषु यथासङ्ख्यं ङेष् प्रत्ययो भवति इति। तत्र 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 कुशा नीलकुशकामुककबरात् इति खलु पठितं, नीलकुश सम्यक् इति खलु उक्तं। तर्हि तस्य अर्थः वर्तते विकारः इत्यनेन सह। तत्र केचन शब्दाः पठिताः सन्ति, केचन च विशिष्टाः अर्थाः पठिताः सन्ति। तैः शब्दैः सह ङीष् प्रत्ययः भवति, परन्तु तत्र यथासङ्ख्यं ये अर्थाः उक्ताः सन्ति तेषु अर्थेषु एव, एवं खलु। तर्हि तत्र कुश इति शब्दः दृश्यते, तस्मात् अयसो विकारः इत्यर्थे नाम एतादृशः यदि विग्रहः अत्र क्रियेत तर्हि अयस्कुशा इति शब्दात् अयस्कुश इति शब्दात् ङीष् स्यात्, अयस्कुशी इति अनिष्टः प्रयोगः स्यात्। तन्मा भूत् एतदर्थम् अत्र विग्रहः इत्थमेव कर्तव्यः। कः? अयस्सहिता कुशा, अयस्कुशा इति उच्यते। सम्यक्। एषा पङ्क्तिः इतोपि स्पष्टतया यदि अवगन्तव्या तर्हि तत्र स्त्रीप्रत्ययप्रकरणे जानपदकुण्डकोणस्थल इत्यादि सूत्रस्य तत्र अधः मूले एव भवन्तः पादटिप्पणीं विलिख्य आगच्छन्तु। तत्र पठित्वा एषा पङ्क्तिः इतोपि स्फुटा भविष्यति। सम्यक्। अत्र यावदपेक्षितं तावद् मया उक्तं, तावदेव च अत्र सद्यः पर्याप्तम्। अन्यथा जानपदकुण्डकोण इति समग्रं सूत्रम् अत्रैव व्याख्यातव्यं भविष्यति। ततः विसर्गसन्धेः पाठद्वयम् इतोपि वर्धनीयं स्यात्। अस्तु तर्हि सद्यः एतावत् पर्याप्तम्। अस्तु, अग्रिमः शब्दः कः? कर्णी। तत्र किमुच्यते? विग्रहः कथमुच्यते? व्याख्यात्र उच्यते विग्रहः, सः द्रष्टव्यः। किमुच्यते? अय इव कर्णौ यस्याः इति विग्रहः। लौह इव कर्णौ यस्याः सा अयस्कर्णी। नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च इति एकं सूत्रं स्त्रीप्रत्ययप्रकरणे पठिष्यते। तेन सूत्रेण अयस्कर्ण इति शब्दात् ङीष् प्रत्ययः भवति। अयस्कर्ण ङी, अयस्कर्ण इ, अयस्कर्ण भत्वात् अलोपः अयस्कर्ण इ, अयस्कर्णी सुप्रत्ययः हल्ङ्यादनसोर्लोपे सति अयस्कर्णी इति सिद्ध्यति इत्यर्थः। परन्तु अस्माकं मुख्यं कार्यं किम् अस्ति? कर्णी इति शब्दे परतः अयस् इत्यस्य यः विसर्गः लभ्यते तस्य नित्यतया सत्वं भवतु इति अस्माकं कार्यम्। अतः अयस्कर्णी इति सिद्ध्यति। समीचीनम्। अग्रे किमुच्यते मूले? अतः किम्? इदानीं दलप्रयोजनमुच्यते, अर्थात् प्रत्युदाहरणानि उच्यन्ते। किमुच्यते? अतः किं गीःकार एवं किल। अतः इति कुतोच्यते इति चेत् नाम अदन्तात्, नाम तत्र सर्वेषु अपि उदाहरणेषु दृष्टं खलु उपरि यः विसर्गः सः अकारात् परतः अस्ति।
सर्वत्र अयस् इत्यत्र यकारात् परतः अकारः अस्ति, ततः परे विसर्गः अस्ति। एवं खलु। अकारात् परतः तत्र सकारः विसर्गः अस्ति, अतः एव तस्य षत्वं भवति। यत्र तु अकारात् परतः नास्ति तत्र न। तादृशं प्रत्युदाहरणं ददाति। किं गीःकार, तर्हि गिरं करोति इति गीःकार इति कश्चन विग्रहः अत्र युक्तियुक्तः चिन्तनीयः। तर्हि पश्यन्तु प्रकृते यः विसर्गः अस्ति सः विसर्गः अकारात् परे नास्ति, सः तु ईकारात् परे अस्ति, अतः तस्य विसर्गस्य सत्वं न भवति, सः तथैव तिष्ठति। पक्षे जिह्वामूलीयमपि कर्तव्यम्। अतः गीहिकारः गीःकारः इति वा तत्र उदाहर्तव्यं। मम पुस्तके कारयेदनन्तरं विसर्गः नास्ति, अतः तत्र विसर्गः योजयितुं शक्यते। विसर्गाभावेपि दोषो नास्ति। विसर्गाभावे अस्य तत्र सम्बोधनम् अस्ति इति ऊह्यं, परन्तु तादृशी क्लिष्टा ऊहा कुतः? साक्षात् लेखनदोष एव अयम् इति तत्र अस्माभिः चिन्तनीयम्। एकक्षणम् अत्र पाठभेदं पश्यामि, अधुनैव ज्ञास्यते। अपि च सम्बोधने प्रयोजनमपि नास्ति लेखनस्य। आम्, विसर्गः एव अयं मम पुस्तके दोषः, लेखनदोषः। अस्तु, अग्रे अनव्ययस्य किम्? अनव्ययस्य इत्युक्तं खलु, नाम सः विसर्गः अनव्ययस्य सकाशात् न लब्धः स्यात्। उच्यते किं? स्वः कामः, एवं खलु। स्वर्गः कामः यस्य, स्वः कामः यस्य, अथवा स्वर्कामयते यः, अथवा स्वर्कामयते, स्वः कामयते, स्वः इति विसर्गः इति अव्ययं, रेफान्तम् अव्ययं, स्वर् इति विशिष्टम् अव्ययं। यद्यपि स्वशब्दस्य अकारान्तः पुल्लिङ्गे सर्वनाम्नः स्वः इति रूपं भवितुमर्हति, परन्तु तद्भिन्नं। प्रकृते तु स्वर् इति अव्ययं वर्तते। तस्य स्वरादिनिपातमव्ययम् इति स्वरादिगणे प्रथमः एव एषः स्वर् इति एवं खलु। अतः एवं रीत्या शब्दभेदः ज्ञेयः। अतः अत्र स्वः कामः इति लभ्यते। तत्र पश्यन्तु, विसर्गः यः वर्तते सः विसर्गः अकारात् परतः अस्ति इति सत्यं, परन्तु अनव्ययस्य नास्ति, अव्ययस्य अस्ति। अव्ययस्य तु नापेक्षितः, तस्य तु न भविष्यति। अतः अत्र स्वः कामः अथवा स्वः कामः इत्येव वक्तव्यम्। स्वर्गस्य इच्छां यः करोति, समीचीनं। ततः समासे किं? यशः करोति। समासे एव भोः, समासे अयं विषयो नास्ति, अन्यत् सर्वं स्यात्। समासो नास्ति चेत् प्रयोजनं नास्ति, एवं किल। अतः यशः करोति नाम उत्तमानि कर्माणि कृत्वा कुलस्य यशः करोति अथवा आत्मनः यशः करोति इति वाक्यस्य पदद्वयम् इदं। तत्र सर्वम् अस्ति, परन्तु समासो नास्ति, अतः विसर्गस्य सत्वं न भवति। विसर्गः तथैव तिष्ठति। अथवा जिह्वामूलीयं वा तत्र अस्माभिः वयं तत्र कुर्याम। यशः करोति, यशः करोति इति वा सम्यक्। गतसूत्रात् अनुत्तरपदस्थस्य इत्यस्य अनुवर्तनं स्वीकृतं खलु। तत् कुतः? तदुच्यते अनुत्तरपदस्थस्य किं? परमयशःकारः। नाम अनुत्तरपदस्थस्य एव विसर्गस्य प्रकृते सत्वं भवति नान्यस्य। परमश्चासौ यशःकारश्च इति कर्मधारयं यदि कुर्मः तर्हि यशःकारः इति उत्तरपदं भवति। तत्र च विसर्गः यः श्रूयते अकारात् परतः कृ धातुः च यस्मात् परे वर्तते कार इत्यत्र, तर्हि सः शकारात् परतः विद्यमानात् अकारात् परतः यः विसर्गः सः अनुत्तरपदस्थः न वर्तते, सः इदानीम् उत्तरपदस्थः वर्तते। यतः कर्मधारये तु पूर्वपदं भवति परम
इति उत्तरपदं भवति यशःकार इति। अतः तत्र सत्सु अपि सर्वेषु अपि निमित्तेषु विसर्गस्य सत्त्वं न भवति। तर्हि विसर्गः सः तथैव तिष्ठति अथवा जिह्वामूलीयम्। अतः परमयशःकारः अथवा परमयशःकारः इत्येव तत्र प्रयोक्तव्यम् इत्यर्थः। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। इदानीं वयम् अन्तिमं सूत्रं विसर्गसन्धिप्रकरणस्य पठामः। तच्च इत्थम् अधःशिरसि पदे। तत्र अधःशिरसि इति प्रथमाविभक्तेः द्विवचनान्तं भवति प्रकृते। आम्, व्याख्याता कथयति षष्ठ्यर्थे प्रथमा नाम अत्र विग्रहः कथम् अधश्च शिरश्च अधःशिरसि प्रथमा अस्ति, परन्तु षष्ठ्यर्थे प्रथमा एषा प्रयुक्ता वर्तते व्यत्ययेन। तच्च अग्रे ज्ञास्यते। व्यत्ययो बहुलं तादृशी अपि व्यवस्था अस्ति। विभक्तिः काचित् दृश्यते, अर्थः कश्चन तत्र भिन्न एव भवति इत्यपि व्याकरणे भवति। एतत् सर्वं सद्यः श्रुत्वा भ्रमः न प्राप्तव्यः। अग्रे महती न सरला एव, परन्तु महती सरला व्यवस्था अग्रे अस्माभिः व्यत्ययो बहुलम् इत्यत्र पठिष्यते। सम्यक्। एतादृशमपि भवति। अस्तु, भवतु। नाम क्वचित् विभक्तेः लुक्, क्वचित् विभक्तिः भवति काचित् अन्या एव, अर्थः कश्चन भिन्नः एव। वेदे सा व्यवस्था भवति, परन्तु प्रकृते वेदाङ्गत्वमस्ति, अतः तादृशी व्यवस्था अत्रापि आचार्येण आचर्यते। भवतु। आम्। किं कथयति व्याख्याता तद्द्रष्टव्यम्। आम्, अत्र किं अनुवर्तते इति आदौ द्रष्टव्यं। नित्यं समासेन उत्तरपदस्थस्य इति अनुवर्तते। विसर्जनीयस्य सः इति अनुवर्तते। पदस्य संहितायाम् इति च अनुवर्तते। अस्तु, व्याख्यातारं पश्यामः किं कथयति। अधःशिरसि इति षष्ठ्यर्थे प्रथमा। षष्ठ्यर्थे उक्तमेव। अस्तु, विसर्जनीयस्य सः इति च अनुवर्तते। अग्रे आगच्छामः। तदाह एतयोरिति। एतयोः कयोः? अधस् इति सकारान्तः यः शब्दः अस्ति तस्य, शिरस् इत्यस्य च। यः विसर्गः तस्य विसर्गस्य मूले सूत्रार्थं पश्यन्तु। एतयोः विसर्गस्य सादेशः स्यात् पदशब्दे परे इति। तयोः सादेशः नाम पदशब्दः यदा परतः भवति। पदे इति सप्तमी अस्ति खलु, अतः तस्मिन्निति निर्दिष्टे पूर्वस्य इति तत्र उपतिष्ठते इत्यपि स्मर्तव्यम्। ततः उदाह्रियते। अधस्पदं तत्र उच्यते। पदस्याधः इति विग्रहः। कथं विग्रहः? पदस्य अधः। समासस्तु अत्र क्लिष्टः, अतः मयूरव्यञ्जकादित्वात् समासः। तादृशानि पदानि येषु समासः प्रसिद्धसमासविधानेन न सिद्ध्यति, तादृशानि पदानि आचार्येण अथवा अस्माभिः तस्य गणस्य मयूरव्यंसकादिगणस्य आकृतिगणत्वात् तादृशानि पदानि तत्र निवेश्यन्ते। अतः पदस्य अधः इति विग्रहः। वस्तुतः रूपं किं साधनीयम्? अधस्पदम् इति खलु साधनीयम्। षष्ठीसमासः वक्तुं न शक्यते, अन्यथा षष्ठ्यन्तस्य पूर्वनिपातः स्यात्। अतः मयूरव्यंसकादयश्च इति एकं सूत्रम् अग्रे विशिष्टं पठिष्यते समासप्रकरणे। तेन सूत्रेण अत्र समासो भवति। अतः अधस् शब्दः पूर्वम् अस्ति, पदशब्दः परतः वर्तते। अधस् इत्यस्य सकारस्य ससजुषोरुः इत्यनेन रुत्वं तस्य विसर्गस्य जिह्वामूलीयत्वं प्राप्तं विकल्पेन, परन्तु तन्नापेक्षितमिति कृत्वा प्रकृते तस्य सत्त्वम् एव भवति। उक्तं खलु व्याख्यात्रा पूर्वम्। उदाहरणस्य आरम्भात् पूर्वं किं? कुप्वोः इत्यस्य अपवादः। कुप्वोः कपौ च इत्यस्य अयम् अपवादो भवति इत्यर्थः। इदं तु अधस् शब्दात् यदा पदशब्दः परतः भवति तदा विसर्गस्य नित्यसत्त्वस्य उदाहरणम्। इदं शिरस् शब्दात् पदशब्दः यदा परतः भवति तत्र पश्यामः।
तत्र उदाह्रियते किं शिरस्पदं कथयति शिरसः पदम् इति विग्रहः एवं खलु अत्र शिरसः पदं शब्दं नाम शिरसः कश्चन भागविशेषः तदर्थम् इदमुच्यते पदशब्दः तदर्थमत्र उच्यते शिरसः पदम् इति विग्रहः इति तर्हि शिरस्पद इति लभ्यते सर्वं सुब्लुक् इत्यादिकं विधाय समासे शिरस्पद इत्यवस्थायां यः सकारः तस्य रुत्वं विसर्गः जिह्वामूलीयत्वं प्राप्तं कुपोः कप्पौ च इत्यनेन परन्तु तत्प्रबाध्य अत्र अस्य विसर्गस्य सत्वमेव नित्यतया भवति अतः शिरस्पदम् इत्येव प्रयुज्यते मूले अत्र अन्यत् किमुक्तं समास इत्येव नाम समासे एव भवति भोः समासः यत्र नास्ति तत्र न अधः पदम् इति पृथक् पृथक् वदामः समासं न कुर्मः तर्हि तत्र विसर्गः एव अथवा पक्षे जिह्वामूली उपधमानीयम् आम् अपि च अधस्पदं शिरस्पदम् इत्यत्रापि जिह्वामूल्यं न उपधमानीयं प्राप्तं भवति केन कुप्वोः कप्वौ च तत्प्रबाध्य सत्वमेव भवति एवं खलु शिरः पदम् इति अग्रे कथयति अत्रापि समासो नास्ति अतः शिरः पदं पृथक् पृथक् पदद्वयम् अतः प्रकृते विसर्गस्य सत्वं न भवति सम्यक् पुनः कथयति अनुत्तरपदस्थस्येव नाम नित्यं समासे अनुत्तरपदस्थस्य इत्यस्मात् अनुत्तरपदस्थस्य इत्यपि अनुवर्तते इत्यर्थः अतः तत्र उच्यते परमशिरः पदम् इत्येव नाम तत्र सत्वं न भवति कुतः परमञ्चैतत् शिरः पदं परमञ्चैतत् शिरस्पदम् इति एवं रीत्या कर्मधारयः यदि कृतः तर्हि शिरः पदम् इत्यस्य उत्तरपदत्वम् आयाति अनुत्तरपदत्वं नायाति उत्तरपदस्थस्य तु विसर्गस्य सत्वं नोक्तम् अत एव अत्र सत्वं न भवति परमशिरः पदम् इति वा अथवा उपधमानीयपक्षे परमशिरः पदम् इति वा प्रयोक्तव्यं सम्यक् अग्रे व्याख्याता कथयति सौत्रक्रमम् अनुरुध्य पुनराह इति किं कस्कादिषु च इति सौत्रक्रमं नाम यद्यपि तत्र कस्कादिषु च इति पूर्वं पठितं वर्तते परन्तु अधश्शिरसि पदम् एतत् सूत्रानन्तरम् अष्टाध्याय्यां कस्कादिषु च इति पठ्यते सम्यक् अतः क्रमानुरोधेन अथवा सूत्रक्रमम् अनुरुध्य पुनः कथयति कस्कादि नाम तस्य पुनः उदाहरणम् अत्र सूत्रक्रमम् आदाय ददाति तत्तु सर्वं वस्तुतः न युज्यते यथा अन्यत्र किं सूत्रक्रमः आश्रय्यते वा न खलु भवतु नाम तर्हि भास्करः भाः करोति एवं खलु भास्करः तत्र भाः करः इत्यवस्थायां तत्र नाम कस्कादिषु च इत्यनेन सूत्रेण विसर्गस्य सत्वं भवति भास्करः इति रूपं सिद्ध्यति तत्र कथयति व्याख्याता अतः इति तपरकरणात् अतः कृकमिकंसकुम्भ इत्यादि इत्यस्य न प्राप्तिरिति सत्त्वप्राप्त्यर्थं कस्कादौ भास्करशब्दस्य पाठ इति भावः किं भोः अवगतं किल नाम अतः कृकमि इत्यत्र अतः इति तपरकरणम् अस्ति भास्कर इत्यत्र भाः कर इत्यवस्थायां भास् इति पूर्वपदं भवति कर इति उत्तरपदं भवति दिवा विभा निशा प्रभा भास्कारान्तानन्ताद् इत्यनेन टप् प्रत्ययः भवति अत्र भास् इति उपपदे सति कृ धातोः टप् प्रत्ययः कः ट इति प्रत्ययः तस्य अ अवशिष्यते भास् कृ अ गुणः धातोः भास्कर भास्कर तदनन्तरं भास् इत्यत्र सकारस्य रुत्वं तस्य विसर्गः च प्राप्तः विसर्गः च भवति अत्र अतः कृगम् इत्यनेन सत्वं वक्तुं न शक्यते कुतः यतः ह्रस्वात् अकारात् परतः नास्ति कः विसर्गः वा न वा
दीर्घात् परतः अस्ति, परन्तु अत्रापि सत्त्वमपेक्षितमिति कृत्वा कस्कादिगणे अयं शब्दः पठितः भास्करः। सम्यक्। व्याख्याता अग्रे कथयति इति विसर्गसन्धिः। मूलकारः अपि अग्रे कथयति इति विसर्गसन्धिप्रकरणम्। समीचीनम्। एवञ्च मित्राणि, सन्धिप्रकरणे विसर्गसन्धिप्रकरणमपि अद्य अत्र सम्पन्नम् अभूत्। इतः परं वयम् अग्रिमं प्रकरणमादाय उपस्थिताः भविष्यामः। सन्धिप्रकरणे अन्तिमः सन्धिः आरप्स्यते, स्वादिसन्धिः। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च विसर्गसन्धिप्रकरणस्यास्य एषः अन्तिमः पाठः, अष्टमः पाठः अस्माकं क्रमे सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।